चित्रं देवानामुदगातानेकं चक्षुर्मित्रस्य वृष्याग्निः अप्राधात्मा प्रथदेव अन्तरिक्षगुं सूर्य आत्मा जगतस्यतः आनादिह विदधते सुष्टि विश्वानरः सविता देव एतु अपि यथा युवानो मत्सथानो विसंदगत विवते मनेखा यदतं कच्छगतहन्नादुग अभिसूर्यः श्रुतं तन्निदेति वसेः तरणि विश्वदर्शतो दोग्यं कृतसु सूर्य विश्वभाभासि रोचनं तत्सूर्यश्च देवत्युतं युक्तं मध्वा ततो व्रतता पुंसञ्जभारा धात्रे वाससपदते सिमसे तन्मृतस्याः वृस्याभिचषसि सूर्यो रूपं करोति।